फिफ्त् श्लोक। न चोर्ध्वं, न चोर्ध्वं, न चाधो, न चाधो, न चान्तर्न बाह्यं, न चान्तर्न बाह्यं, न मध्यं, न मध्यं, न तिर्यक्, न तिर्यक्, न पूर्वापरादिक्, न पूर्वापरादिक्, वियद्व्यापकत्वात्, वियद्व्यापकत्वात्, अखण्डैकरूपः, अखण्डैकरूपः। We'll join. वियद्व्यापकत्वादखण्डैकरूपः, वियद्व्यापकत्वादखण्डैकरूपः, तदेकोऽवशिष्टः शिवः केवलोऽहम्, तदेकोऽवशिष्टः शिवः केवलोऽहम्। With tune. न चोर्ध्वं न चाधो न चान्तर्न बाह्यं, न चोर्ध्वं न चाधो न चान्तर्न बाह्यं, न मध्यं न तिर्यं न पूर्वापरादिक्, न मध्यं न तिर्यं न पूर्वापरादिक्, वियद्व्यापकत्वादखण्डैकरूपः, वियद्व्यापकत्वादखण्डैकरूपः, तदेकोऽवशिष्टः शिवः केवलोऽहम्, तदेकोऽवशिष्टः शिवः केवलोऽहम्। फुल् श्लोक। न चोर्ध्वं न चाधो न चान्तर्न बाह्यं, न मध्यं न तिर्यं न पूर्वापरादिक्, वियद्व्यापकत्वादखण्डैकरूपः, तदेकोऽवशिष्टः शिवः केवलोऽहम्, तदेकोऽवशिष्टः शिवः केवलोऽहम्।